अगोचरशक्तयः। स्वीकृतं कार्यं यदि अहं परित्यजामि तर्हि तत् मम राजत्वस्य एव अपमाननाय इति विचिन्त्य दृढव्रतः त्रिविक्रमः पुनरपि वृक्षस्य समीपं गतवान्। वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः यथापूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, भोः राजन्, भवान् अमानुषीम् अगोचरीं काञ्चित् शक्तिं सम्पादयितुं यतमानः स्यात्। तथा चेत् एतस्यां भयङ्कररात्रौ अस्मिन् घोरे श्मशाने विविधानि कष्टानि भवता सम्मुखीकरणीयानि भवेयुः इति भाति मम। विभिन्नाः कथाः घटनाः च श्रुत्वा केचन भ्रमम् अनुभवन्ति यत् अनायासेन अगोचरशक्तिः लब्धुं शक्या इति। पुनः केचन काकतालीयघटनानाम् आधारेण ऊहां कुर्वन्ति यत् मम अगोचरशक्तिबलम् अस्ति इति। अपरे केचन भ्रमम् अनुभवन्ति यत् गुर्वादीनाम् अनुग्रहेण मया अगोचरशक्तिः प्राप्ता अस्ति इति। तादृशं भ्रमं भवान् मा अनुभवतु इति उद्देशेन हिमकरनामकस्य राजकुमारस्य कथां विस्तारेण श्रावयामि। मार्गायासपरिहारार्थं तां कथां श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। तुङ्गभद्रानदीतीरे कमलापुरं नाम लघु राज्यम् आसीत्। तस्य राज्यस्य युवराजः आसीत् हिमकरः। युवराजः हिमकरः मन्त्रिणः पुत्री चारुमती, सेनाधिपतेः पुत्रः भद्रवर्मा च बाल्यतः एव स्नेहिताः आसन्। हिमकरः भद्रवर्माः च 10 वर्षाणि यावत् मिलित्वा गुरुकुले विद्याभ्यासं कृतवन्तौ। तौ श्रद्धया विद्याभ्यासं कुरुतः स्म। सर्वेषु अपि विषयेषु तयोः एव अग्रगण्यता भवति स्म। एतौ सदा सहैव आधिक्येन भवतः स्म इति कारणतः सहाध्यायिनः वदन्ति स्म यत् एतौ रामलक्ष्मणौ एव इति। केचन अल्पमतयः एतयोः उपहासं कुर्वन्ति स्म। तथापि तौ एतादृशं सर्वम् अपरिगणयन्तौ परस्परस्नेहेन व्यवहरन्तौ अध्ययने निरतौ भवतः स्म। अथ कदाचित् तयोः अध्ययनं समाप्तम्। गुरुकुलतः स्वराज्यं प्रति आगमनसमये यथा भद्रवर्मा न जानीयत् तथा गुरुकुलस्य प्रधानाचार्यः हिमकरं विशिष्टां परकायप्रवेशविद्यां बोधितवान्। आचार्यस्य आशीर्वादं प्राप्तवन्तौ उभौ अपि स्वराज्यं प्रति गतवन्तौ। प्रासादस्य प्रधानद्वारस्य पुरतः विद्यमाने क्रीडाङ्गणे प्रतिदिनं सायङ्काले युवकानां मध्ये विविधाः स्पर्धाः प्रचलन्ति स्म। कदाचित् धावनस्पर्धायां कस्यचित् सेनानायकस्य पुत्रः हिमकरं पराजितवान्। सः अहङ्कारेण विविधवचनैः हिमकरं निन्दितवान्। परन्तु हिमकरः कामपि प्रतिक्रियाम् अप्रकटयन् मौनं ततः गतवान्। परन्तु तस्मिन् दिने रात्रौ एव सेनानायकस्य पुत्रं कश्चित् विषजन्तुः दष्टवान्। अतः सः मासं यावत् शय्याम् आश्रितवान्। पुनः कदाचित् वृन्दावने आस्थानवैद्यस्य पुत्रः विना कारणं हिमकरेण सह
कलहं कृत्वा तस्य उपरि शिलाखण्डं क्षिप्तवान्। एतस्मात् हिमकरस्य अधिकः व्रणः न जातः, परन्तु वैद्यस्य पुत्रः तस्मिन् दिने एव यदा सस्यानां जलसेचनं कुर्वन् आसीत् तदा सर्पः तं दष्टवान्। तस्य पितुः वैद्यकीयसाहाय्येन सः जीवितवान्। एषः विषयः हिमकरेण ज्ञातः। चारुमती अतीव सुन्दरी आसीत्। तस्याः विषये हिमकरस्य भद्रवर्मणः च अनुरागः आसीत्। कदाचित् ते त्रयः अपि महाराजस्य उद्याने विहारार्थं गतवन्तः। तत्र विचित्रं नाम अकाले आम्रवृक्षस्य उपरि एकं फलम् आसीत्। तत् फलं दृष्टवती चारुमती। तत् फलम् आनीय ददातु इति तौ उभौ अपि सूचितवती। अनुक्षणम् एव भद्रवर्मा वृक्षम् आरोढुम् उद्युक्तः। हिमकरः अपि तत् फलं चारुमत्यै दातुम् इच्छन् वृक्षम् आरोढुम् उद्युक्तः। तस्मिन् क्षणे सः किञ्चित् दूरे मृतं शुकम् एकं दृष्टवान्। अनुक्षणम् एव सः आत्मना अधीतायाः परकायप्रवेशविद्यायाः साहाय्येन शुकस्य शरीरं प्रविश्य वृक्षम् आरुह्य फलम् आनीतवान्। पुनः स्वशरीरं प्रविश्य फलं चारुमत्यै दत्तवान्। एतत् सर्वं क्षणार्धे एव प्रवृत्तम्। एतत् दृष्टवान् भद्रवर्मा कोपम् असहमानः, भोः राजकुमार, एतत्तु अन्यायमस्ति। वृक्षम् आरोढुं भवतः सहना नास्ति, अतः मन्त्रतन्त्रम् आश्रित्य भवान् फलम् आनीतवान्। एतादृशम् अनुचितं कार्यं कर्तुं किं भवतः लज्जा न भवति? क्षत्रियकुलजाताः कदापि कार्यसाधनार्थं वाममार्गं न आश्रयन्ति, किन्तु भवता तदेव कृतम्। धिक् भवन्तम्। यदि धैर्यमस्ति तर्हि रणरङ्गे स्थित्वा युद्धं करोतु। तदा एव क्षत्रियाणां महत्त्वं प्रमाणितं भवति। परन्तु कुयुक्त्या यत् क्रियते तत् वीरस्य शोभाकरं न इति क्रोधमिश्रितस्वरेण उच्चैः वदन् वृक्षतः अवतरन् अधः पतितवान्। तदा भद्रवर्मणः पादस्य अस्थिभङ्गः जातः। एतस्मात् कारणतः मासत्रयं यावत् सः चलितुं न शक्तवान्। एतादृशघटनानन्तरं हिमकरः ज्ञातवान् यत् काचित् अदृष्टशक्तिः मम साहाय्यं करोति। तस्मात् ये मां निन्दन्ति तेषां दण्डनं भवति। एतावत्पर्यन्तं प्रवृत्ताः घटनाः एव अत्र प्रमाणः इति। याः घटनाः घटिताः ताः सर्वाः काकतालीयाः न इति तस्य मनः वदति स्म। मां ये द्विषन्ति ते सर्वे कष्टम् अनुभविष्यन्ति इति दृढविश्वासः हिमकरे उत्पन्नः। राजकुमारः मन्त्रिणः पुत्र्यां चारुमत्याम् अनुरक्तः इति ज्ञातवान् राजा एकदा हिमकरम् उक्तवान्, भवतः पट्टाभिषेकं करणीयः इति चिन्तितवान् अस्मि अहम्। तस्मिन् समये एव भवतः विवाहः भविष्यति चेदपि वरम् एव। एतस्मिन् विषये मन्त्रिणा सह चर्चां करोमि किम् इति। स्वपिता स्वस्य मनोभिलाषाम् अवगतवान् इति ज्ञात्वा हिमकरः सम्मतिपूर्वकं मन्दहासं प्रकटितवान्। अन्यां राजकुमारीं परिणयतु इति पिता अनुरोधं न कृतवान् इत्यतः हिमकरः अतीव सन्तुष्टः अभवत्। एतां शुभवार्तां चारुमतीं श्रावयितुम् इच्छन् हिमकरः सायङ्काले नदीविहारार्थम् आगच्छतु इति वार्तां चारुमत्यै प्रेषितवान्। एतां वार्तां प्राप्तवती चारुमती
सायंकाले निश्चितसमये नदीसमीपम् आगतवती। परन्तु अनिरीक्षितरूपेण भद्रवर्मा अपि तया सह नदीविहारार्थं प्रस्थितवान् आसीत्। अतः त्रयः अपि उडुपेन लघुद्वीपं प्रति प्रस्थितवन्तः। विहारं समाप्य प्रत्यागमनसमये उभौ अपि स्वपितुः निर्णयं श्रावितवान् हिमकरः। एतं विषयं ज्ञात्वा भद्रवर्मा नितरां सन्तुष्टः भविष्यति इति हिमकरः भावितवान् आसीत्। यतः भद्रवर्मा अपि चारुमत्याम् अनुरक्तः अस्ति इति सः न जानाति स्म। यदि तथा आज्ञा स्यात् तर्हि तस्मिन् समये स्वविवाहविषयं सः न अवदिष्यत् एव। भद्रवर्मा शीघ्रकोपी निर्भयः च। सः आघातकरम् एतं विवाहप्रस्तावं श्रुत्वा महता कोपेन हिमकरं दूषितवान्। भवान् राजकुमारः इति कारणतः स्वस्य अधिकारस्य दुरुपयोगं कुर्वन् अस्ति। अहं चारुमत्याम् अनुरक्तः इति भवान् जानन् अपि तां परिणेतुम् उद्युक्तः अस्ति। भवान् मित्रद्रोही। भवतः पिता राजा, चारुमत्याः पिता मन्त्री। अतः भवतः इच्छा पूरिता भविष्यति। भवान् एतादृशः दुष्टः इति मया न ज्ञातम् आसीत्। यदि भवती क्षात्रधर्मः अस्ति तर्हि इदानीम् एव भवान् मया सह बाहुयुद्धं करोतु। अधिकारबलात् तरुण्याः परिणयेन किं वा साध्यते भवता? न किमपि। मया सह युद्धं कृत्वा स्वबाहुबलं प्रमाणीकृत्य तां परिणयतु इति वदन् युद्धार्थम् आहूतवान्। चारुमती एतं सर्वं पश्यन्ती अपि अपश्यन्ती इव निर्लिप्ता सती उपविष्टवती आसीत्। हिमकरः कोपस्य निग्रहणं कुर्वन् अल्पे एव काले भद्रवर्मणः कोपः शान्तः भवेत् इति चिन्तयन् मौनं स्थितवान्। परन्तु भद्रवर्मा क्रोधेन खङ्गं कोशात् आकृष्य युद्धार्थं सिद्धः अभवत्। इतः परं तूष्णीं स्थित्या न किमपि प्रयोजनम् इति विचिन्त्य हिमकरः पूर्वतनघटनाः सर्वाः स्मरन् भद्रवर्मणः मणिबन्धं दृढं गृहीतवान्। परन्तु भद्रवर्मा अपि आवेशेन तस्य उपरि आक्रमणं कर्तुं प्रयत्नं कृतवान्। तदा उडुपः जले निमज्जितः। प्रथममेव नद्यां पतिता चारुमती पृष्ठतः अदृष्ट्वा तीरं प्रति तरितुम् उद्युक्ता। हिमकरेण सह भद्रवर्मा अपि जले पतितवान्। भद्रवर्मणः कारणतः एव एतत् सर्वं प्रवृत्तम् इति हिमकरः यदा चिन्तयन् आसीत् तदा उडुपस्य अग्रभागे तस्य शिरसः घट्टनं जातम्। एतस्मात् सः मूर्छितः जातः। यदा सः सचेतनः जातः तदा भद्रवर्मा हिमकरस्य उदरं नुदन् तेन पीतं जलं बहिः आनेतुं प्रयतमानः आसीत्। तस्य पार्श्वे एव चारुमती आसीत्। हिमकरं यदा उत्थितवान् तदा भद्रवर्मा कोपेन तं दृष्ट्वा वेगेन ततः निर्गतवान्। तदा चारुमती हिमकरम् उक्तवती, भवान् उत्तमं तरणं जानाति चेदपि किमर्थं शिरसः घट्टनं प्राप्तवान् इत्यस्य कारणं विवृण्वन् भद्रवर्मा रहस्यमेकं माम् उक्तवान्। मयि विद्यमानया कयाचित् अगोचरशक्त्या मम शत्रवः कष्टम् अनुभवन्ति इति। कदाचित् शत्रूणां मरणम् अपि भवेत् इति सः माम् उक्तवान् इति। एतत् श्रुत्वा हिमकरः चारुमतीं किमपि प्रष्टुं यावत् उद्युक्तः तावता एव सा ततः वेगेन गतवती। एतदनन्तरं हिमकरः अन्तःपुरं गत्वा पितरम् उक्तवान्,
इदानीं विवाहस्य इच्छा नास्ति, किञ्चित् कालं यावत् देशपर्यटनं करोमि इति। अनन्तरं पितुः आज्ञां प्राप्तवान्, सः देशपर्यटनार्थं गतवान्। वेतालः एवं कथां समाप्य अवदत्, भोः राजन्, हिमकरस्य एतादृशविचित्रव्यवहारस्य अन्तरङ्गं किम् अस्ति? किमर्थं सः विवाहार्थम् अनुमतिं दत्त्वा अपि अन्ते देशपर्यटनार्थं गतवान्? यदि अहं चारुमतीं वृणोमि तर्हि भद्रवर्मणः अगोचरीशक्तिः मां बाधेत इति चिन्तयन् सः भीतः वा? अथवा भद्रवर्मा मां रक्षितवान् इति कृतज्ञताभावनया चारुमत्याः परिणयविचारं परित्यक्तवान् वा सः? अथवा परिणयप्रस्तावनिराकारस्य अन्यत् एव विशिष्टं कारणं स्यात् वा? एतादृशसन्देहानाम् उत्तरं भवान् जानन् अपि यदि न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा त्रिविक्रमः मौनं स्थातुम् अशक्तः सन्, अत्र अन्यत् किमपि कारणं नास्ति। पूर्वं हिमकरः स्वस्मिन् विद्यमानायाम् अगोचरशक्त्यां विश्वसितवान् आसीत्। अतः भद्रवर्मणा सह यदा कलहः प्रवर्तमानः आसीत् तदा हिमकरः चिन्तितवान् आसीत् यत् भद्रवर्मा जले निमज्जेत् इति, परन्तु स्वयमेव जले निमज्जितः अभवत्। अतः अगोचरशक्त्याः विषये तस्य विश्वासः अपगतः। यः अगोचरशक्तौ एव न विश्वसिति सः कथं वा भावयेत् यत् अन्यस्मिन् सा अस्ति इति? अतः एतत्तु सिद्धं यत् भद्रवर्मतः हिमकरः भीतः न इति। चारुमती मयि अनुरागवती इति हिमकरः चिन्तितवान् आसीत्, किन्तु नौकातः पतिता चारुमती कस्यापि अपायम् अचिन्तयन्ती स्वप्राणरक्षार्थं तीरं यदा गतवती तदा हिमकरः निर्णीतवान् यत् चारुमती मयि अनुरागवती न इति। अतः सः चारुमत्याः परिणयविचारं परित्यक्तवान्। पितरम् उक्तवान् यत् अहं देशपर्यटनं कर्तुम् इच्छामि इति। एवं चारुमत्यां तस्य अनुरागः एव न आसीत् इत्यतः प्राणान् रक्षितवतः भद्रवर्मणः निमित्तं चारुमतीविषयकम् अनुरागं परित्यक्तवान् इति चिन्तनम् अपि सर्वथा अयुक्तम् एव इति। एवं वदतः राज्ञः मौनभङ्गः यदा जातः तदा शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथा पूर्वं वृक्षस्य शाखाम् अवलम्बितवान्। कथा समाप्ता।